सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सुशर्मा कस्यचन लघुदेशस्य राजा। प्रजानां सुखं कथं स्यात् इति सर्वदा चिन्तयति स्म सः। अथ कदाचित् इन्दुधरः नाम राजा तस्य देशम् आगतः। उभौ अपि विहारार्थं गतौ। तदवसरे सुशर्मा अपृच्छत्, भवतः देशः तु मम देशात् अपि सुविशालः, तथापि भवतः राज्ये शान्तिसुखादयः अधिकाः। तत् कथं? मम राज्ये शान्तिसुखादिकं वर्धयितुं मया किं करणीयम् इति। मम राज्ये 4 प्रहरिणः सन्ति। तेषां कारणतः सुखशान्त्यादयः मम देशे स्थिराः इति अवदत् इन्दुधरः। 4 प्रहरिणः एव किं समग्रां सुखशान्त्यादिव्यवस्थां निर्वहन्ति? महते आश्चर्याय एतत्। अतः अहं तैः सह समालोचितुम् इच्छामि। तेषां मार्गदर्शनं प्राप्य मम देशे अपि योग्यां व्यवस्थां परिकल्पयिष्यामि। कृपया तेषां मेलनाय अनुज्ञा दीयताम् इति प्रार्थितवान् सुशर्मा। तदा हसन् उक्तवान् इन्दुधरः, तेषां मेलनं न सम्भाव्यते। कथं तत्? आश्चर्येण अपृच्छत् सुशर्मा। यतः ते सन्ति अमूर्तरूपाः। मया न अवगतः भवतः कथनस्य आशयः। अमूर्ताः कथं प्रहरीकार्यं कर्तुम् अर्हेयुः? ते सन्ति सत्यप्रेमन्यायत्यागाः। ते एव मम देशस्य प्रहरिणः। ते असत्यात्, घृणातः, अन्यायात्, स्वार्थात् च मम मद्देशस्य च रक्षणं कुर्वन्ति। ते 4 अपि शक्तिमन्तः यथा स्युः तथा व्यवस्थाम् अहं करोमि। सामर्थ्यं प्राप्य ते 4 देशं सुष्ठुतया परिरक्षन्ति। मम तु पूर्णम् अवधानं भवति तेषां 4 पोषणविषये। क्षणं विचिन्त्य अवदत् सुशर्मा, युक्तम् उक्तं भवता। मम देशे अपि तेषां पोषणाय योग्यां व्यवस्थां करिष्यामि। ततः मम देशः अपि अचिरात् एव शान्तिसुखोपेतः भवितुम् अर्हति इति।